सङ्कष्टनाशना गणपतिस्तोत्रं प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यामायुष्कामार्धसिद्धये प्रथमं वक्रतुण्डं चा एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्दकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च दूरवर्णं तदाष्टमम् नवमम्बालचन्द्रं चा दशमन्तु नायकम् एकादशं गणपतिं द्वादशन्तु गजाननं द्वादशैतानि नित्री सन्ध्यं यः पटेन्नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो विद्यार्थिलभते विद्यां धनार्दि लभते धनं पुत्रार्दि लभते पुत्रान् मोक्षार्दि लभते गतिं जपेद् गणपतिस्तोत्रं षट् निर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्योभ्र